नमः ओम प्रभुत्यै नमः ओम विभुत्यै नमः ओम विद्यायै नमः ओम परमात्मने नमः परमात्माय नमः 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 देव्यै नमः हृदये नमः स्वाहाय नमः सुदाय नमः ओम सुदाय नमः धन्याय नमः हिरण्मय्यै नमः लक्ष्म्यै नमः नित्यपुष्टायै नमः विभावध्यै नमः वधित्यै नमः नित्यै नमः दीप्ताय नमः वसुदायै नमः वसुधारिण्यै नमः कमलायै नमः कान्तायै नमः कामाक्ष्यै नमः मृदायै नमः दीप्तायै नमः लोकशोकविनाशिने नमः ॐ धर्मलयायै नमः ॐ भस्मप्रियायै नमः ॐ भस्महस्ताय नमः भस्महस्ते नमः भस्मभूषणे नमः पद्मोद्भाय नमः पद्ममुख्यै नमः पद्मनाभप्रियाय नमः रमायै नमः पद्माधराय नमः देव्यै नमः पद्मिन्यै नमः इन्द्राय नमः इन्दुशीतलाय नमः अग्धालचरण्ये नमः मुट्टे नमः शिवाय नमः शिवगद्यै नमः सत्ये नमः बलायै नमः विश्वचरण्ये नमः दारिद्र्यनाशिन्ये नमः धनलक्ष्मी नमः धान्यलक्ष्मी नमः सौभाग्यलक्ष्मी नमः वीर्यलक्ष्मी नमः विजयलक्ष्मी नमः गजलक्ष्मी नमः सन्तानलक्ष्मी नमः माङ्गल्यलक्ष्मी नमः गृहलक्ष्मी नमः महालक्ष्मी अंबिका स्वरूपाय वाहन देवताभ्यो नमो नमः। ओम भूर्भुवः वाहन महालक्ष्मी देवताभ्यो नमः। द्रह्ण्यं भर्गो देवस्य धियो यो न प्रचोदयात्। अमृतं ब्रह्मा परमेश्वराभ्यो नमः। वाहन देवताभ्यो नमः। महानैवेद्यं नैवेदयामि। ॐ गौरी विमाय ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। महादेवी विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। सर्वदार्थे सर्वजयर्थे सर्वमृदीनाप्नोति सर्वं जयति। इति वाहन महालक्ष्मी देवताभ्यो नमः। आनन्दकर्पूर ज्योतिः।